प्रार्थनां वदामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्ति समन्वितम्। अस्मिन् वर्गे समासस्य वर्गे भवद्भ्यः सर्वेभ्यः स्वागतम्। एतद् गत एकवर्षेण एतादृशः वर्गः चलति। वयं भिन्नभिन्नविषयान् पठितवन्तः। शास्त्रे प्रतिपादितान् विषयान् वयम् अत्र स्वीकृतवन्तः। तत्र भिन्नभिन्नव्याकरणांशान् स्वीकृत्य वयं पठितवन्तः। तर्हि तादृशप्रकरणे अस्माकम् अन्तिमं प्रकरणं कारकप्रकरणम् इति आसीत्, कारकमिति आसीत्। सः वर्गः समाप्तः। इदानीं सर्वेषाम् इच्छानुसारं समासः इति विषयम् अधिकृत्य किञ्चित् वयं पठामः। समासः इति पाठने अत्र वैयाकरणसिद्धान्तकौमुदी इति आधारग्रन्थः नास्ति। अत्र वयं जानीमः संस्कृतभारत्याः समासः इति एकं लघुपुस्तकमस्ति। तस्य आधारेण अत्र पाठनं भवति। आधारग्रन्थः सः। सन्दर्भानुसारम् अन्यान् विषयान् अपि योजयामि। मुख्यतः आधारग्रन्थः सः भवति। तस्मात् तत्र सूत्रार्थविवरणम् इत्यादिकं न, प्रायोगिकरूपेण समासस्य प्रयोगः कथं भवति इति विषये अत्र चर्चा भवति। तदर्थं भिन्नभिन्न उपायान् वयं पश्यामः। तत्र तदाधारेण वयम् अग्रे गच्छामः इति एतस्य वर्गस्य स्वभावः। ये जनाः ये अस्माकं तत्र सहभागिनः नवीनाः सन्ति, तेषां कृते इयं सूचना। अन्ये तु जानन्ति एव, कारणं मम इतः पूर्वमपि ते बहुषु वर्गेषु आगतवन्तः इति ते वस्तुतः जानन्ति एतस्य वर्गस्य स्वभावः कीदृशः इति। समासप्रकरणम् इति विषयः कश्चन दीर्घः विषयः एषः। किञ्चित् यदा प्रतिसप्ताहम् एकः कालांशः भवति। यदा अधिकतया अत्र भवन्तः US मध्ये निवासिनः सन्ति, भवतां शुक्रवासरस्य रात्रौ अस्मिन् समये प्रतिसप्ताहम् एषः वर्गः भवति। येन केनापि प्रकारेण यस्मिन् दिने न भवति तद्दिने तु अहं सूचनां प्रयच्छामि। तर्हि आहत्य इदानीं वर्गस्य कालावधि इत्युक्ते कति वर्गाः भवन्ति इति अहमपि न जानामि। कारणम् इदं प्रकरणम् इदं प्रथमतया आरब्धम् इति कृत्वा तत्र अग्रे कति दिनानि कति सप्ताहः एतस्य कृते भवेत् इति मम हस्ते उत्तरं नास्ति। यदा समाप्तं भवति तदा समाप्तं भवति इत्यस्ति। तेन एवं प्रतीक्षा न करणीया एतद् एकं 5 सप्ताहस्य वर्गः वा 10 सप्ताहस्य वर्गः वा इति नास्ति। विषयस्य समाप्तिपर्यन्तं विषयम् एतं वर्गं गच्छति अग्रे। तस्य कारणम् एतदस्ति, ममापि कल्पना नास्ति। मम विवरणानुसारं
कति दिनानि अपेक्षितानि भवन्ति इति मम कल्पना नास्ति। कदाचित् वयम् आरभ्य केषाञ्चन दिनानाम् अनन्तरं वयं कदाचित् अवगन्तुं शक्नुमः इतोपि कति वर्गाः अपेक्षिताः भवन्ति इति। आरम्भे तु तथा नास्ति। इदानीं किञ्चित् अनन्तता अस्ति अत्र। अन्तताविषये अहं वक्तुं न शक्नोमि इति एतस्य वर्गस्य स्वभावः। अनन्तरं अत्र एतस्य तावदेव वक्तव्यमस्ति एतस्य औपचारिकरूपेण। अनन्तरं साक्षात् वयं वर्गस्य आरम्भं कर्तुं शक्नुमः इति मम भासते। समासः इति अस्ति। तर्हि तत्र समासप्रवेशात् पूर्वं ये अत्र भवन्ति तेषां किञ्चिदेक रिफ्रेश् इति आवश्यकमस्ति। समासः इति भाषायाः कस्मिन् भागे आयाति, तत्र भाषायां तत्र आरम्भे किं किं भवन्ति, समासप्रवेशात् पूर्वं समास अध्ययनात् पूर्वं केषुचित् विषयेषु तत्र किञ्चित् पूर्वधारणा आवश्यकी भवति। तदाधारेण वयम् अग्रे समासस्य अध्ययनं कर्तुं शक्नुमः। तस्मात् अहम् आरम्भे इदानीं किञ्चित् सामान्यव्याकरणनियमान् यथा वाक्यं पदम् इत्यादि विषये किञ्चित् प्रतिपादयामि। तदनन्तरं कारणम् अत्र पदानां समसनमस्ति, अनेकस्य पदस्य एकपदीभवनमस्ति वस्तुतः समासः। तस्मात् पदं नाम किं, पदस्य स्वरूपं किं भवति, तत्र वाक्यपदस्य स्थानं किमस्ति इत्यादि विषये अपि ईषद्मात्रम् अस्माभिः ज्ञातव्यमस्ति। ये कारकं पठितवन्तः ते किञ्चित् जानन्ति, अन्ये तु तादृशविषये किञ्चित् अधिकं न जानीयुः। यदि जानन्ति चेत् चिन्ता नास्ति, तेषां किञ्चित् अधिकलाभाय भवति इत्यस्ति। तस्मात् वयम् अग्रे किञ्चित् गच्छामः। किञ्चित् पूर्वपीठिका इति विषयः इदानीम् आरभते। अर्थात् समासप्रवेशात् पूर्वं समासपठनाय पूर्वसिद्धता इति अत्र विषयः अस्ति। तत्र पश्यतु, इदानीं भवन्तः मम स्क्रीन् द्रष्टुं शक्नुवन्ति। तत्र किञ्चित् एवमस्ति, तत्र एतत् समासः इति पुस्तकं नास्ति, एतत् अपरमेकं साफ्ट्वेर् अस्ति। अहं तद् भवतां पुरतः उपस्थापयन् अस्मि। तत्र पश्यामः वयं तत्र यदा वाक्यं पदम् इति विषये वयम् आरम्भं कुर्मः। किं नाम वाक्यम्, अनन्तरं किं नाम पदं, तदनन्तरं पुनः पदस्य पदे किं किं वर्तते, पदस्य भेदाः, पदे किं किं वर्तते, प्रत्ययाः के, अनन्तरं पुनः वृत्ति इति। तावत्पर्यन्तं समासप्रवेशपर्यन्तम् एकं सोपानमस्ति तत्। अर्थात् वृत्ति इति अनन्तरं पुनः समासः इति विषयः भवति। तर्हि तत्र वयं पश्यामः, तत्र पश्यतु, यदा वाक्यं पदं च इति अस्ति, तत्र एवमस्ति, अर्थवत् पदानां समूहः वाक्यं भवति। एतत् सरलं कार्यम्, एतत् भवन्तः जानन्ति एतत् सर्वं। तथापि किञ्चित् एकवारं वयं किञ्चित् एकवारं पुनः किं रिफ्रेश् इति वयं वदामः खलु, यदा तदर्थं यदा अर्थवत् पदानां समूहः वाक्यमिति सामान्यं विवरणमस्ति। वर्णानाम् अर्थवान् समूहः पदम् इति अस्ति। अर्थात् पदं नाम, वाक्यं नाम अर्थवत् पदानां समूहः, वर्णानाम् अर्थवान् समूहः पदम् इति अस्ति। यदा पदम् इति विषये वयं किञ्चित् पश्यामः, तत्र पश्यतु, तत्र वर्णाः सन्ति, अनन्तरं पदमस्ति। तत्र एवं पश्यतु, यदा रामः इति एकं पदं, रामः इति पदे एतावन्तः वर्णाः सन्ति। तत्र ऋ आ म आ विसर्गः इति तत्र रामः। फलम् इति वयम् एकं पदं स्वीकुर्मः, तर्हि तत्र भ आ ल आ अम् इति वर्णाः भवन्ति। तर्हि अनन्तरं खादति इति एकं तत्र क्रियापदं, ख आ द आ त इ इति वर्णाः। तर्हि एवं पश्यतु, अत्र रामः फलं खादति इति पदत्रयम् अस्मिन् वाक्ये अस्ति। रामः फलं खादति इति पदत्रयम्।
तत्र तद् एवं तत्र भिन्नरूपेण तत्र दर्शितमस्ति कारण एतानि पदानि सन्ति इति एतस्य आशयः अर्थात् रामः फलं खादति इति पदत्रयम् अत्र अस्ति तानि पदानि मिलित्वा तत्र किं भवति तानि पदानि मिलित्वा रामः फलं खादति इति वाक्यं भवति रामः फलं खादति इति वाक्यं भवति तत्र वस्तुतः समासज्ञानार्थम् ऑडियो अपि अस्ति वाक्यस्य पदस्य च ज्ञानम् अत्यावश्यकम् ऑडियो वस्तुतः आवश्यकता नास्ति ऑडियो तु मम ऑडियो भवतः आयाति तर्हि पुनः ऑडियो द्वयस्य आवश्यकता नास्ति इति अहं पश्यामि एतावत् एतत् अस्ति तत्र इदानीं भवन्तः एतद् वाक्यम् अनन्तरं पदम् अनन्तरं वर्णाः इति भाषायाः यूनिट् त्रयम् इति मुख्यं तत्र बेस् यूनिट् इति वर्णः सेकेण्ड् यूनिट् इति पदं थर्ड् यूनिट् इति वाक्यं वाक्यादेव अर्थबोधः भवति न तु वर्णात् न तु पदात् वयं चिन्तयामः कदाचित् एकं पदं वयं वदामः खलु तर्हि अर्थबोधः भवति खलु इति भवतां संशयः भवति परन्तु तथा अर्थबोधः न भवति अर्थबोधः भवतां मनसि क्रियापदम् अस्ति इति भवति तस्मात् क्रियापदं तु आवश्यकमेव भवति तत्र यदा उदाहरणं यदा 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 एकः वदति भवान् कुतः आगच्छति इति प्रश्नः तर्हि एकः उक्तवान् गृहतः तर्हि भवन्तः वदति अरे अत्र क्रियापदं नास्ति परन्तु अर्थबोधः जातः गृहतः आगच्छति इति अर्थबोधः जातः तत्र क्रियापदं नास्ति खलु तर्हि कथम् इति परन्तु तत्र भवतां मनसि अंडर्स्टूड् अस्ति क्रियापदं तत्र गम्यमानक्रिया अस्ति इत्युक्ते भवतां मनसि सा आगच्छति इति सा क्रिया भवतां मनसि अस्ति इति कृत्वा भवति क्रियापदं विना वाक्यं पूर्णं न भवति इति तत्र वाक्यलक्षणं नाम केवलं पदानां समूहः वाक्यं न भवति तत्र एक क्रियापदम् अनिवार्यमस्ति क्रियापदेन विना वाक्यं न भवति एकस्मिन् पदे एकं क्रियापदम् अनिवार्यमस्ति इति तत् महत्वपूर्णः विषयः इति एतत् तर्हि यूनिट् त्रयम् अस्माभिः ज्ञातं किं किम् अस्ति वाक्यं पदम् अनन्तरं वर्णः इति तत्र एवमस्ति तदनन्तरं वयम् अग्रे इदानीम् अस्माकं विषयः पदस्य समासः नाम पदानां मध्ये भवति समासः कुत्र भवति समासः पदानां मध्ये समासः भवति तस्मात् पदम् इति विषये अस्माभिः किञ्चित् अधिकं चिन्तनीयं भवति पदम् इति अस्ति पदं नाम सुबन्तम् अनन्तरं तिङन्तम् एतत् द्वयमस्ति पदम् इति तदर्थं व्याकरणशास्त्रे सूत्रमेकमस्ति किमस्ति सुप्तिङन्तं पदम् इति अस्ति सुप्तिङन्तं पदम् सुप्तिङन्तं पदम् इत्युक्ते सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति अर्थः अर्थात् सुबन्तशब्दानां तिङन्तशब्दानां पदम् इति नाम तर्हि सुबन्तशब्दाः इत्युक्ते तदेक टेक्निकल टर्म् अस्ति पारिभाषिकः शब्दः सुबन्तं नाम नामपदं तिङन्तं नाम क्रियापदम् इत्यर्थः सुबन्तम् इत्युक्ते नामपदं तिङन्तम् इत्युक्ते क्रियापदम् इति तस्य विवरणम् अस्ति अर्थात् सुबन्तम् इत्यस्य पश्यतु अत्र उदाहरणं दत्तमस्ति नामपदानां रामः फलं हस्तेन इत्यादि अर्थात् एतानि सर्वाणि कानि नामरूपाणि नामपदानि तस्मादेव वदति सत्त्वप्रधानानि नामानि इति वदति किं वदति सत्त्वप्रधानानि नामानि यद् अत्र न दृश्यते तद् भवन्तः नोट् कृत्वा स्थापयन्ति चेत् योग्यं भवति भवते अनन्तरं स्मरणाय एतद् आवश्यकं भवति कारणम् एतत् सर्वं समासपुस्तकं तत्र नास्ति कुत्रचित् अहम् इतः वदामि कुत्रचित् अहं समासपुस्तकात् वदामि तर्हि अत्र एवमस्ति सत्त्वप्रधानानि नामानि इति अस्ति तदेव नामपदम् इति तर्हि तत्र सत्त्वप्रधानानि भवन्ति रामः फलं हस्तेन इत्यादिकं द्रव्यवाचकशब्दाः भवन्ति तत्र सत्त्वार्थकशब्दाः क्रियापदं नाम भावप्रधानमस्ति क्रियाप्रधानं तस्मादेव व्यापारः तत्र प्रधानमस्ति खादति गच्छति पश्यतु इत्यादि तत्र
उदाहरणानि दत्तानि सन्ति। वयम् इदानीं पदस्य एवं भागद्वयं किं किमस्ति इति विभागद्वयं नामपदानि क्रियापदानि च इति अस्ति। तत्र वयं पुनः अग्रे गच्छामः तर्हि तत्र एवमस्ति पदम् इति विषयः। पदम् इत्यत्र पुनः तत्र भागद्वयमस्ति। पदम् इत्यत्र भागद्वयं किं किमस्ति? प्रथमभागः तत्र प्रकृतिः, द्वितीयभागः तत्र प्रत्ययः इति भवति। प्रकृतिः प्रत्ययः इति भवति। तत्र अहं किञ्चित् एनिमेशन् अपि दर्शयितुं प्रयत्नं करिष्यामि। एकक्षणम्। यथा रामस्य इति एकं सुबन्तं पदं, तत्र राम इति प्रकृतिः, स्य इति प्रत्ययः। नामपदस्य प्रकृतिः प्रातिपदिकम् इत्युच्यते। यथा अत्र राम इति प्रातिपदिकम्, एवमेव अस्ति इति एकं क्रियापदं, तत्र अस् इति प्रकृतिः, ति इति प्रत्ययः। क्रियापदेषु प्रकृतिः धातुः इत्युच्यते। यथा अस् इति धातुः। एतद् भवन्तः इदानीं दृष्टवन्तः। तत्र इदानीं स्पष्टं जातं यदि प्रकृति नाम किमस्ति, प्रत्ययः नाम किमस्ति इति। यदा अत्र एतदेव विवृतमस्ति। पश्यतु, रामस्य इति पदे राम इति प्रकृतिः, स्य इति प्रत्ययः। नामपदेषु प्रकृतिः प्रातिपदिकम् इत्युच्यते, क्रियापदेषु प्रकृतिः धातुः इत्युच्यते। इति एतस्य एवं पदविभागः। पदस्य एकं पदं वयं स्वीकुर्मः, तं पदं विभज्य वयं पश्यामः, तर्हि प्रकृति प्रत्ययः इति भवति। नामरूपाणामपि भवति, क्रियारूपाणामपि एवं प्रकृति प्रत्ययभेदः भवति इत्यर्थः। तत्र तावत् उक्त्वा वयं पुनः अग्रे गच्छामः। तर्हि पदविषये भवन्तः इदानीं किञ्चित् ईषत् मात्रं ज्ञातवन्तः। अग्रे गच्छामः। तत्र पश्यतु, प्रत्ययः इदानीं किं किं जातम् अस्माभिः दृष्टं। वाक्यं, पदं, वर्णाः, तदनन्तरं पदं, तत्रापि क्रियापदं, नामपदं, सुबन्तं, तिङन्तं, तत्र पुनः प्रकृति प्रत्ययः। प्रत्ययाः, प्रत्ययानां स्वरूपं किमस्ति? प्रत्ययाः बहवः प्रत्ययाः भवन्ति। तत्र पश्यतु, प्रत्ययाः बहवः सन्ति। यथा तत्र किं किमस्ति? सुप्पु प्रत्ययाः, अनन्तरं तत्र किं किमस्ति? तद्धितप्रत्ययाः, स्त्रीप्रत्ययाः, तिङ् प्रत्ययाः, कृत् प्रत्ययाः, सनादिप्रत्ययाः इति भिन्न प्रकारस्य प्रत्ययाः भवन्ति। तत्र पदाद् पदम् इति भवति। तत्र तदेव एतत् पश्यन्तु भवन्तः, सुप् इति अस्ति। अत्र तिङ् इति अस्ति। सुप्पु प्रत्ययः यस्य अन्ते भवति तत् सुबन्तम् इत्युच्यते। तिङ् प्रत्ययः यस्य अन्ते भवति तत् तिङन्तम् इत्युच्यते। कृत् प्रत्ययः यस्य अन्ते भवति कृदन्त शब्दः। तद्धित अन्ते भवति चेत् तद्धितान्त शब्दः। स्त्री प्रत्ययः भवति चेत् स्त्रीलिङ्ग शब्दाः भवन्ति, तत्र स्त्री प्रत्ययान्ताः। एवं सनादि प्रत्ययान्ताः। एवं तत्र पदानां भेदः भवति। एकैकस्य प्रत्ययस्य आधारेण तत्र शब्देषु, पदेषु तत्र भेदाः भवन्ति। सुबन्तः, तद्धितान्तः, स्त्री प्रत्ययान्तः, तिङ् प्रत्ययान्तः, कृत् प्रत्ययान्तः, सनादि प्रत्ययान्ताः इति तत्र एकैकस्य प्रत्ययस्य अनुसारं शब्देषु तत्र परिवर्तनं भवति। इति प्रत्ययाः एवमेव प्रकाराः भवन्ति इति एकः विषयः। तर्हि तदनन्तरं पुनः वयम् अग्रे गच्छामः। एतत् सर्वे भवन्तः जानन्ति। यदा पदेषु एते प्रत्ययाः भवन्ति, एते सुप्पु प्रत्ययाः भवन्ति। वस्तुतः एतदेव समासस्य कृते अस्मभ्यम् आवश्यकं भवति। कारणं तत्र एतस्य परिचयेन विना समासं पठितुं कष्टं भवति। कारणं तत्र अस्माभिः विभक्ति अवगमनम् आवश्यकमस्ति।
अन्यथा समासं कर्तुं वयं न शक्नुमः। विभक्तीनाम् अवगमनम् अर्थात् समासाय समासस्य स्प्लिटिंग उभयमपि यदा व्यस्तता समस्तता इति व्यष्टि समष्टि इति वयं वदामः खलु यदा उभयतापि यदा यदा राजपुरुषः इति एकं पदं तर्हि राजपुरुषः इति राज्ञः पुरुषः इति तस्य विग्रहः कर्तव्यः भवति। तर्हि सुबन्धशब्दानां परिचयः आवश्यकः यदा नामरूपाणां परिचयः आवश्यकः तद्विना किञ्चित् कष्टं भवति। तर्हि सुप् प्रत्ययाः के भवन्ति अत्र एते सुप् प्रत्ययाः भवन्ति। पश्यतु प्रथमा विभक्तौ सु औजस् द्वितीया विभक्तौ अम् औट् शस् तृतीया विभक्तौ टा भ्यां भिस् चतुर्थी विभक्ति ङेभ्यां भ्यस् पंचमी विभक्ति ङसि भ्यां भ्यस् अनन्तरं षष्ठी विभक्ति ङस् ओस् आम् अनन्तरं सप्तमी विभक्ति नी ओस् सुप् इति एते तत्र प्रत्ययाः। एते प्रत्ययाः प्रातिपदिकेन अथवा प्रकृत्या सह मिलित्वा सुबन्धशब्दानां व्युत्पत्ति भवति इत्यर्थः। यदा उदाहरणाय राम प्लस्सु रामः रमा प्लस्सु रमा फल प्लस्सु फलं राजन् प्लस्सु राजा इति तत्सर्वं प्रथम एकवचनं सु इति प्रथम एकवचनं तस्यापि किञ्चित् एनिमेशन् पश्यामः वयं। सप्त विभक्तयः सन्ति द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी इति एकस्यामपि विभक्तौ त्रयः प्रत्ययाः भवन्ति। तेषां क्रमेण एकवचनं द्विवचनं बहुवचनम् इति नाम। तत्र यदा शब्देन एकः पदार्थः वक्तव्यः भवति तदा एकवचनं, यदा द्वौ पदार्थौ वक्तव्यौ तदा द्विवचनं, यदा च द्वाभ्याम् अधिकाः पदार्थाः वक्तव्याः तदा बहुवचनं प्रयोक्तव्यम् इति क्रमः। पूर्वोक्तक्रमेण विभक्तिप्रत्ययाः इत्थं सन्ति। सु औ जस् टा भ्यां भिस् ङे भ्यां भ्यस् ङसि भ्यां भ्यस् ङस् ओस् आम् ङि ओस् सुप् इति एतेषां प्रत्ययानां स्वरूपमस्ति। पश्यतु इदानीम् इति पदस्य व्युत्पत्ति एवं भवति। अर्थात् भवन्तः इदानीं रामेण इति वदन्ति इत्युक्ते तस्य आशयः राम प्लस् इति रामेण इति भवति। रामाभ्याम् इति भवन्तः कथयन्ति तर्हि राम प्लस् भ्यां रामाभ्यां। तर्हि पदानां स्वरूपानुसारं पदानि एवं भवन्ति। यदा प्रातिपदिकानि भिन्न भिन्न अन्तानि भवन्ति अनन्तरं लिङ्गानि भवन्ति। अर्थात् केवलम् एकप्रकारकः एव न भवति। रामः इति भवति, रमा इति भिन्नं भवति, फलम् इति भिन्नं भवति। यदा राजन् इति प्रथम एकवचने राजा इति भवति। तस्य कारणं तत्र अन्तलिङ्गानुसारम् अर्थात् अकारान्त इकारान्त उकारान्तादि तत्र एकैकस्य प्रातिपदिकस्य अथवा प्रकृतेः अन्तः भिन्नः भवति। यदा राम इति अकारान्त, कवि इति इकारान्त, गुरु इति उकारान्त, तर्हि तदाधारेण रूपेषु भेदानि भवन्ति। तस्मादेव यदा रामेण रामाभ्यां रामैः इति भवति, गुरुणा गुरुभ्यां गुरुभिः इति भवति। तृतीया एव अस्ति, रामेण इति एकत्र भवति, अन्यत्र तु राम रामेण भवति, गुरु गुरुणा इति भवति। तर्हि गुरुणा गुरुभ्यां रामैः इति भवति बहुवचनं, परन्तु गुरुभिः इति तृतीया बहुवचनं भवति। तस्य कारणं शब्दस्य अन्तता केन वर्णेन तस्य शब्दस्य अन्ते कः वर्णः अन्ते भवति इति एकः विषयः। द्वितीयः विषयः तत्र किं भवति, तत्र लिङ्गानुसारमपि भेदः भवति। अर्थात् पुल्लिङ्गे स्त्रीलिङ्गे
नपुंसकलिङ्गे च भेदाः भवन्ति। तेन प्रत्ययः तु समानः एव अस्ति, प्रत्यये तु भेदः नास्ति। रामः इत्यत्रापि सुप्रत्ययः अस्ति, रमा इत्यत्रापि सुप्रत्ययः अस्ति, फलम् इत्यत्रापि सुप्रत्ययः अस्ति, राजा इत्यत्रापि सुप्रत्ययः अस्ति। तत्तु स्थिरमस्ति। तस्य भेदः अनन्तकोटिशब्दाः सन्ति, अनन्तकोटिनामानि नामपदानि सन्ति, परन्तु प्रत्ययः 21 एते एव प्रत्ययाः भवन्ति। यदा प्रत्ययानाम् अनन्तता नास्ति, शब्दानां पदानाम् अनन्तता अस्ति। प्रत्ययानां तु प्रत्ययाः तु नामरूपनिमित्तं ये प्रत्ययाः इत्युक्ते एते एव प्रत्ययाः भवन्ति, अन्ये प्रत्ययाः न, एतदेव भवति इति एतस्य एकं प्राथमिकं कार्यं। तदा वयम् अग्रे गच्छामः। तेन कारणेन एतद् भवन्तः जानन्ति, एतद् विशेषतया वक्तव्यं नास्ति। किमर्थं रामः रामौ रामाः, हे राम हे रामौ हे रामाः इति तत्सिद्धरूपमस्ति। रामं रामौ रामान्, रामेण रामाभ्यां रामैः, रामाय रामाभ्यां रामेभ्यः, रामाद् रामाभ्यां रामेभ्यः, रामस्य रामयोः रामाणां, रामे रामयोः रामेषु इति एकं पुल्लिङ्ग अकारान्त पुल्लिङ्ग एकवचनस्य एकं रूपं तत्र दर्शितमस्ति परिचयाय। पश्यतु, इदानीं वयम् अग्रे गच्छामः। अत्र एतद् मुख्यमस्ति। संस्कृतव्याकरणे वृत्तिः इति कश्चन शब्दः अस्ति। वृत्तिः इत्युक्ते तस्य एवमर्थं, यत्र अनेके शब्दाः एकीभूय एकं विशिष्टम् अर्थं बोधयन्ति, तत्र वृत्तिः अस्ति इत्युच्यते। यदा उदाहरणाय कृत् इति एकं वृत्तिः अस्ति, कृत् इति एकं वृत्तिः अस्ति। किमर्थं? तत्र पदद्वयं मिलित्वा एकम् अर्थं बोधयति। कथं? करोति इति कारकः। पश्यतु, कारकः इति शब्दः, कारकः इति शब्दः कृदन्तशब्दः। तत्र अर्थः भवति तस्य, तत्र करोति इति कारकः। तत्र पश्यतु, अनेके शब्दाः एकीभूय एकं विशिष्टम् अर्थं बोधयति। करोति इत्यस्य एकः अर्थः, इति इत्यस्य अपरः अर्थः, परन्तु एतद्द्वयं मिलित्वा तत्र किं करोति? तत्र एकं विशिष्टम् अर्थं दर्शयति। करोति इति कारकः इति भवति। तत्र कृ धातोः तत्र प्रत्ययः भवति। तद्धितप्रत्ययः तत्रापि एवमस्ति वृत्ति। रघोः अपत्यं, राघवः, रघोः अपत्यं राघवः इति शब्दः तद्धितरूपमस्ति। एतत् इदं रूपं तद्धितरूपमस्ति, रघोः अपत्यम् इति। तर्हि इयं वृत्तिः तद्धितवृत्तिः। तर्हि प्रथमवृत्ति कृत्वृत्ति, द्वितीयवृत्ति तद्धितवृत्ति, तृतीया वृत्तिः अस्ति तत्र पश्यतु समासः। समासः इति एका वृत्तिः अस्ति। किमर्थं? तत्रापि एवं शब्दद्वयं वा शब्दत्रयं वा मिलित्वा अनेके शब्दाः एकीभूय एकं विशिष्टम् अर्थं बोधयति। उदाहरणाय तत्र दत्तमस्ति सीतायाः पतिः सीतापतिः इति। सीतायाः पतिः सीतापतिः इति तत्र प्रयोगः। तत्र पश्यतु, तत्र समासः भवति। तत्र सीतायाः पतिः इति तत्र पश्यतु, कृत्वृत्ति तद्धितवृत्ति समासवृत्ति सर्वेषु भेदः अस्ति, सर्वं समानं नास्ति, एकैकस्य एकैकस्वभावः। तदनन्तरं पुनः एकशेषः इति काचन वृत्तिः अस्ति। यदा वयं द्विवचनेषु वयं सर्वं पश्यामः, यदा वृक्षश्च वृक्षश्च वृक्षौ इति, तत्र किमस्ति? एकशेषः भवति। तत्र वृक्षः इति प्रथमशब्दः, पुनः वृक्षः इति द्वितीयशब्दः। यदा द्विवचनं भवति तत्र किं भवति? वृक्षौ इति एकः शब्दः शिष्यते, एकः शब्दः शिष्यते। तस्मात् एतस्य नाम एकशेषः इति। एकः शब्दः अत्र शिष्यते इति कृत्वा एकशेषः इति तस्य प्रयोगः भवति। वृक्षश्च वृक्षश्च
वृक्षौ इति प्रयोगः। एषा वृत्ति यदा रामश्च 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 रामौ इति भवति एकशेषवृत्ति इति उच्यते। एकशेषवृत्ति इति वदति। अन्यत् केचन प्रत्ययाः सनादिप्रत्ययाः इति केचन प्रत्ययाः भवन्ति। तत् कालान्तरे वयं पठामः। सन् इत्यादि केचन प्रत्ययाः किञ्चित् 10-12 प्रत्ययाः भवन्ति। सनाद्यन्तः इति वदन्ति। तेषां धातुसंज्ञा भवति। सनाद्यन्तः धातवः इति अस्ति। तत्र सनाद्यन्तवृत्ति इति एका वृत्तिः अस्ति। तत्र भिन्नभिन्नशब्दाः भवन्ति। उदाहरणाय तत्र पठितुम् इच्छति इति एकं पदं, पिपठिषति इति पदं। तत्र ज्ञातुम् इच्छा, जिज्ञासा, जिज्ञासा इति शब्दः। श्रोतुम् इच्छा, शुश्रूषा, श्रोतुम् इच्छति, शुश्रूषति। गन्तुम् इच्छा, जिगमिषा, गन्तुम् इच्छति, जिगमिषति। अहं जिगमिषामि, अहं जिगमिषामि इत्युक्ते अहं गन्तुम् इच्छामि इत्यर्थः। अहं पिपठिष्यामि इत्युक्ते अहं पठितुम् इच्छामि इत्यर्थः। एवम् एतादृशशब्दाः अपि व्युत्पद्यन्ते। एतादृशशब्दाः अपि भाषायां प्रसिद्धाः शब्दाः भवन्ति। एतेषां शब्दानां सनाद्यन्तशब्दाः इत्युच्यन्ते। तत् सा एका वृत्तिः अस्ति, सनाद्यन्तवृत्ति इत्युच्यते। सनाद्यन्तवृत्ति इति एतस्य नाम भवति। एवम् आहत्य पञ्चवृत्तयः सन्ति। पञ्चवृत्तयः यत्र अनेके पदाः, यत्र अनेके शब्दाः एकीभूय एकं विशिष्टम् अर्थं बोधयन्ति, तत्र वृत्तिः इति तस्य प्रयोगः भवति। वृत्तिः इति तस्य लोके प्रसिद्ध पारिभाषिकः शब्दः अस्ति। एतत् ज्ञातमिति मन्ये। एतत् शास्त्रेषु वृत्ति इति उच्यते। तत्र अस्माभिः समासवृत्ति इति विषयः अस्माकम् अध्ययनस्य विषयः। इदानीं वयं अस्माकं विषयपर्यन्तं वयम् आगतवन्तः। वस्तुतः अस्माकं तत्र यदा यः विषयः अस्माभिः अध्येतव्यः तस्य विषयस्य एवं स्वरूपम् अस्ति। तर्हि पञ्चसु वृत्तिषु अन्यतमा वृत्ति अस्ति समासः। अत्रापि किमस्ति, अनेके शब्दाः एकीभूय एकं विशिष्टम् अर्थं बोधयन्ति इति अस्ति। तत्र एवं तस्य स्वभावः। तदनन्तरं वयम् अग्रे वयं गच्छामः। तत्र इदानीं तत्र एकैकविषयः तत्र समासप्रवेशः इति भवति। इदानीम् अस्मिन् विषये वयं किञ्चित् पश्यामः। पश्यतु, समासः नाम किं भवति इति। अत्र एवमस्ति, तत्र प्रथमं प्रकरणमस्ति अस्मिन्। तत्र अस्ति अथ समासः इति अस्ति। समासः नाम किं? समसनं समासः इति अस्ति। समसनं समासः। समसनं नाम किमस्ति? समसनम् इत्युक्ते तत्र एवमस्ति, अनेकस्य पदस्य एकपदी भवनं समासः। समासस्य डेफिनिशन् एवमस्ति, अनेकस्य पदस्य एकपदी भवनं समासः इति उच्यते। यदा उदाहरणाय तत्र पश्यतु, अत्र उक्तमस्ति यथा सीतायाः पतिः सीतापतिः इति प्रयोगः। सीतायाः पतिः सीतापतिः इति अस्ति। समासः कुत्र भवति? समासः सुबन्तानां भवति, न तु तिङन्तानां। तिङन्तानां पूर्णतः न भवति इत्यपि नास्ति। क्वचित् कुत्रचित् किं भवति? तत्र सुबन्ततिङन्तयोः अपि कुत्रचित् भवति, न भवति इति न। यदा तद् विशेषसमासः, यदा घातदमोदद इत्यादि शब्दाः भवन्ति। घातदमोदद इति यदा भवतां यदा जाह्नवी शिबिरमासीत्, तन्मध्ये भोजनकाले
भोजनकालस्य कृते भवतां टैम् टेबल् पश्यतु, तत्र मुद्रितमस्ति खाददमोदद इति। खाददमोदद इत्युक्ते भोजनकालः इत्यर्थः। तादृश बहवः शब्दाः भाषायां सन्ति, समास सन्ति, तत्र बहवः शब्दाः भवन्ति, तादृश प्रायोगिकाः शब्दाः सन्दर्भानुसारं तस्मिन् अहं तत्र वदामि। यदा यदा समयः भवति सन्दर्भानुसारं तद् भवति। पश्यतु, अत्र समासः युगपत् द्वयोः सुबन्धयोः भवति। द्वन्द्वे तु युगपत् बहूनामपि भवति। अर्थात् अन्येषु समासस्य स्वभावानुसारं केवलं द्वन्द्वसमासे बहूनामपि शब्दानाम् एकपदीभवनं भवति। अन्येषु समासेषु द्वयोः सुबन्तयोः किं भवति, समासः भवति। सुबन्तयोः इति वयं जानीमः नामपदयोः इत्यर्थः। तत्र समासः युगपत् द्वयोः सुबन्तयोः भवति। द्वन्द्वे तु युगपत् बहूनामपि। यथा तत्र पश्यामः, यदा पश्यतु, राजपुरुष आगमनम् इति अस्ति। राजपुरुष आगमनम् इति एकं पदम्। तर्हि तस्य पदस्य वयं कथं समासं कुर्मः इति प्रश्नः। तर्हि तस्य उत्तरमस्ति, तत्र एवमस्ति, प्रथमं तत्र राजपुरुषः इत्यस्य समासः करणीयः। राज्ञः पुरुषः राजपुरुषः इति भवति। अयं कः समासः इत्यादि विषये वयम् अग्रे पश्यामः। एतत् समासविषये इंट्रोडक्टरी पार्ट् अस्ति। राज्ञः पुरुषः राजपुरुषः इति भवति। तदनन्तरं पुनः अग्रे समासः भवति राजपुरुषस्य आगमनम् इति। राजपुरुषागमनम् इति भवति। तत्र राजपुरुषस्य आगमनं राजपुरुषागमनम् इति भवति। तर्हि एवं तत्र समासः भवति। इदानीं पश्यतु, एतस्मिन् विषये यदा अनेकपदस्य एकपदीभवनं समासः, उदाहरणं यथा सीतायाः पतिः समासः सुबन्तानां भवति, न तु तिङन्तानां। तत्र पुनः समासः युगपत् द्वयोः सुबन्धयोः भवति। द्वन्द्वे तु युगपत् बहूनामपि। यथा राजपुरुषागमनं, राज्ञः पुरुषः राजपुरुषः, राजपुरुषस्य आगमनं राजपुरुषागमनम् इति भवति। तत्र किञ्चित् वयम् इतः अपि पश्यामः। तत्रापि दत्तमस्ति, यदा यदा पश्यतु, तत्र एतस्य वाक्येन किञ्चित् विवरणमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। अत्र द्वयोः बहूनां वा पदानाम् एकपदीभवनं समासः, एतदेव समसनं समासः इति वाक्येन उच्यते। सीतायाः पतिः सीतापतिः। सीतापतिः इति नूतनं पृथक् पदम्, अतः एतस्य सीतापतिः सीतापति सीतापतयः इत्यादीनि तत्र सिद्धरूपं भवति। अर्थात् सीतापति इति पृथक् पदम् अभवत्। तर्हि तस्य सिद्धरूपं सीतापतिः सीतापतिः सीतापतयः इति तत्र भवति। एकक्षणम्। द्वयोः पदयोः एकपदीभवनम् एव समासः इत्युच्यते। उदाहरणं यथा सीतायाः पतिः। अत्र सीतायाः इति एकं पदं, पतिः इति एकं पदम्। एतयोः द्वयोः पदयोः मेलनेन सीतापतिः इति नूतनः शब्दः सम्पद्यते। अत्र एतयोः द्वयोः पदयोः एकपदीभवनं यदस्ति तदेव समासः इत्युच्यते। अत्र समस्तपदेन एकीभूतेन विशिष्टः एकार्थः उच्यते। पश्यतु, एवं समासस्य व्युत्पत्तिः भवति। एवम् एकपदपदयोः मध्ये किञ्चित् वयम् अग्रे गच्छामः। तत्र पश्यतु, समासस्य निमित्तानि कानि, समासस्य निमित्तानि, कदा समासः भवति इति कश्चन विषयः। तत्र एवमस्ति, ततः पूर्वं तत्र एते शब्दाः ज्ञातव्याः भवन्ति। तत्र
समासस्य करणे कानिचन निमित्तानि भवन्ति। कानि तानि इति सुबन्तपदानि, समर्थानि पदानि, समासकरणे इच्छा, समासविधायकं सूत्रम् इति चत्वारः अंशाः तत्र भवन्ति। कारण समासः इति अनिवार्यं नास्ति, समासः इति स्वेच्छा अस्ति। भवन्तः सीतायाः पतिः इत्यपि वक्तुं शक्नुवन्ति, सीतापति इत्यपि वक्तुं शक्नुवन्ति। सीतापतिः इत्येव वक्तव्यम् इति नियमः नास्ति। तस्मादेव समासकरणे इच्छा इति वक्तुः इच्छा भवति समासः। तत्र एवं नियमः नास्ति, तथा करणीयमिति। तेन एतेषु सुबन्तपदानि, समर्थानि पदानि, तदनन्तरं समासकरणे इच्छा, समासविधायकं सूत्रम्, एतेषु विषयेषु अपि किञ्चित् वयम् ईषन्मात्रं पश्यामः। तत्र प्रथमम् अस्ति सुबन्तपदानि। तद्वयम् इदानीं दृष्टवन्तः। पूर्वं यदा वयम् अस्माकम् आरम्भे वयम् एतत् दृष्टवन्तः। अर्थात् समासः सुबन्तानां नामपदानां मध्ये एव भवति इति उक्तम्। अर्थात् परस्पर अन्वितयोः सुबन्तयोः समासः भवति इति भवतां पुस्तके तत्र दत्तमस्ति। यदा एतस्मिन् तत्र यदा यदा एवमस्ति हरिहर गुर परस्पर अन्वितयोः सुबन्तयोः समासः भवति इति अस्ति। एकवारं तत्र पश्यतु, एतदपि दर्शयामि तेन सह। अत्र हरिहरगुरवः इति अस्ति, तदहं वक्तुं पूर्वं किञ्चित् स्किप् अभवत्। हरिश्च हरश्च गुरुश्च द्वन्द्वसमासे अहम् उक्तवान्। द्वन्द्वसमासे तत्र अनेकानां पदानां तत्र भवति इति उक्तम्। एतदेव परस्परान्वितयोः सुबन्तयोः समासः भवति इति उक्तम्। परस्परान्वितयोः समासयोः तत्र यदा उदाहरणं तत्र राज्ञः पुत्रः, तत्र राज्ञः पुत्रः राजपुत्रः इति भवति तत्र समासः। राज्ञः पुत्रः राजपुत्रः इति भवति। अत्र द्वयोः पतयोः परस्पर अन्वयः अस्ति। यदि परस्पर अन्वयः नास्ति तर्हि समासः न भवति, तद् आवश्यकमस्ति। यत्र परस्परान्वयः नास्ति तत्र न समासः, तत्र समासः न भवति इति नियमः। तत्र पश्यतु, यथा उदाहरणाय एतत् सर्वं भवतां पुस्तके अस्ति। भवति दर्शनं राज्ञः पुत्रः चोरस्य धावति इति तत्र दृश्यते। अत्र समासः न भवति। किमर्थं? तत्र परस्परान्वयः नास्ति। भवति इति दर्शनमिति, भवति दर्शनम्, एतयोर्मध्ये समासः न भवति। तत्र पश्यतु, अत्र राज्ञः दर्शने अन्वयः, कारण राज्ञः दर्शनम् इति अस्ति। तर्हि राज्ञः दर्शने अन्वयः। पुत्रस्य चोरे अन्वयः, चोरस्य पुत्रः धावति, चोरस्य पुत्रः धावति। राज्ञः दर्शनं भवति इति अन्वयः अस्ति। राज्ञः दर्शनं भवति, चोरस्य पुत्रः धावति इति अस्ति। तर्हि अत्र पश्यतु, अत्रापि राज्ञः इति अस्ति, पुत्रः इति समीपम् आगतमस्ति, परन्तु अत्र अन्वयः भवति, अत्र समासः भवति वा? राज्ञः पुत्रः इत्यत्र समासः न भवति। किमर्थं? तत्र परस्पर अन्वयः नास्ति। अत्र राज्ञः केन सह अन्वयः? राज्ञः दर्शनम् इत्यनेन सह अन्वयः। पुत्रः इति पुत्रशब्दस्य चोरस्य इत्यनेन अन्वयः। तर्हि राज्ञः इति पुत्रः इति एतयोः द्वयोः शब्दयोर्मध्ये अन्वयः नास्ति। तत्र परस्परान्वयः नास्ति इति कृत्वा तत्र किं न भवति? तत्र समासः न भवति। दृश्यते राज्ञः पुत्रः इति, पूर्वं वयं कृतवन्तः राज्ञः पुत्रः इत्यस्य राजपुत्रः इति, परन्तु अत्र न भवति। किमर्थं? तत्र परस्पर अन्वयः नास्ति, परस्पर सम्बन्धः नास्ति।
महोदय हरि ओम्। परस्पर अन्वयः नास्ति इत्युक्ते परस्पर अर्थसम्बन्धः नास्ति इति। सम्बन्धः नास्ति इत्यर्थः। अन्वयः नाम सम्बन्धः, अन्वयः नाम परस्पर अर्थसम्बन्धः। राजशब्दस्य पुत्रशब्दस्य च परस्पर अन्वयाभावात् न समासः, तत्र समासः न भवति, कारणं तत्र परस्पर अन्वयः नास्ति। परस्पर अन्वयः नास्ति, दृश्यते, अत्रापि दृश्यते राज्ञः पुरुषः इति समीपं, राज्ञः तदुत्तरं पुत्रः इति दृश्यते, तर्हि तत्र समासः भवति वा? न भवति। तस्य एतदेव कारणं। तत्र वाक्यं पुनर् उक्तुं शक्यते वा? राज्ञः दर्शनं भवति, चोरस्य पुत्रः धावति इति वाक्यद्वयमस्ति अत्र। पश्यतु, कुत्रचित् कुत्रचित् अहम् उक्तवान्, क्वचित् तिङन्तयोः सुबन्ततिङन्तयोश्च समासः श्रूयते, परन्तु विरलतया। तत्र एवं नास्ति, तत् सामान्यं नास्ति, सर्वदा भवति इति नास्ति, कुत्रचित् भवति। क्वचित् तिङन्तयोः अनन्तरं सुबन्ततिङन्तयोश्च समासः श्रूयते। यथा एतदहम् उक्तवान्, किमस्ति, खादत मोदत इति अहं पूर्वम् उक्तवान्, भवतां पुरतः उक्तवान् एतत्। अनन्तरं यदा पश्यतु, एहि यवम् इति एकः शब्दः, एहि यवम् इति तदेक कृषिक्षेत्रेषु प्रयुज्यमानः शब्दः। यदा यवादिकं कृषि कृत्वा यदा आनयति, स कालः तेन शब्देन सूच्यते, एहि यवम् इति। यदा कृषिकाल उत्तरं यदस्ति, तत्र तस्य कालस्य सूचकम् अस्ति इदं पदं, किन्तु एतानि परिगणितानि इति सर्वत्र कर्तुं न शक्यते, कारणम् एतेषां प्रयोगः विशेषार्थे कुत्रचित् भवति, एते सामान्यतः तत्र प्रयोगः एतेषां नास्ति। यदा पूर्वमुक्तं, द्वन्द्वसमासे बहूनां पदानां समासः भवति एकत्र, क्वचित् बहुव्रीहौ तत्पुरुषे च बहूनामपि सुबन्धानां युगपत् समासः भवति, क्वचित् विशेषसन्दर्भेषु, सर्वदा न भवति। तदेव क्वचित् बहुव्रीहौ तत्पुरुषे च बहूनामपि सुबन्धानां युगपत् समासः भवति। तस्य यथा तत्र पश्यतु, एवमस्ति, यथा रूपवती इति अस्ति, यथा रूपवती इति तत्र एकं पदमस्ति, तत्र रूपवती इति पदमस्ति, समासे श्रूयमाणं तद् भिन्नः विषयः। यदा तत्र रूपवती इति अस्ति, तत्र एक प्रयोगः अस्ति, तस्य विवरणं तु अनन्तरम् अहम् अग्रे करिष्यामि, तत्र अग्रे तस्य विवरणं तत्र भविष्यति। अनन्तरं तत्र भागद्वयमस्ति, समासे पूर्वपदम् इत्यपि अस्ति, उत्तरपदम् इत्यपि अस्ति। समासे पूर्वपदम् उत्तरपदं, पूर्वत्र श्रूयमाणं पदं पूर्वपदमिति, उत्तरत्र श्रूयमाणं पदम् उपपदमिति च व्यवह्रियते। यथा तत्र एतदपि पश्यामः, यथा चोराद्भयम् इति अस्ति, तत्र पदद्वयं, चोरात् इत्यपि अस्ति, भयम् इत्यपि अस्ति। तर्हि अत्र चोर इति पूर्वपदं, भयम् इति उत्तरपदम्। एतत् टेक्निकल टर्म् अस्ति, अस्माभिः अग्रे पूर्वपदम् उत्तरपदम् इति बहुत्र वक्तव्यं भवति। तर्हि पूर्वपदम् इत्युक्ते किं, यत् प्रथमं पदं यदस्ति तत् पूर्वपदम् इत्युच्यते। तदनन्तरं द्वितीयं यत् पदमस्ति तत् किं भवति, उत्तरपदम् इत्युच्यते। समासे तत्र समस्तपदे पूर्वरूपेण यः पदम् अस्ति तत् पूर्वपदम्, उत्तररूपेण यत् पदम् अस्ति तत् उत्तरपदम्, एवं वा समस्तपदे? समस्तपदे न भवति, समस्तपदे तस्य आवश्यकता नास्ति खलु, तद् व्यवहाराय पूर्वपदम् उत्तरपदम् इति। यदा समासात् पूर्वं समासोत्तरं तु एकपदमेव भवति खलु, पुनः पूर्वपदम् उत्तरपदम् इति तु न भवति खलु। समासे जाते
पुनः पदद्वयं न भवति खलु। समासे जाते आम्। एकं पदं भवति, तत्र एकः प्रत्ययः भवति, अत्र पदद्वयम् अस्ति। तर्हि व्यवहारार्थं वयं वदामः, तर्हि चोरभयम् इत्यत्र पूर्वपदं चोर इति अस्ति, उत्तरपदं भयम् इति अस्ति, परन्तु तद् व्यस्तपदं मनसि, व्यस्तपदानि मनसि निधाय वयं वदामः। यदि समस्तपदं जायते तदनन्तरं पुनः पदद्वयं नास्ति खलु, उत्तरपदं पूर्वपदम् उत्तरपदम् इति, तदेकमेव अस्ति खलु पुनः। अतः समासात् पूर्वम् एषः विषयः भवति। समासे जाते तत्र पश्यतु, तत्र लिखितमस्ति समासे जाते पूर्वपदम् उत्तरपदं च प्रातिपदिकरूपेण स्थितं भवति। अर्थद्वयं मिलित्वा चोरभय इति एकं प्रातिपदिकं भवति। चोरभय इति प्रातिपदिकं भवति चेत् तस्मात् पुनः प्रथमा एकवचनस्य प्रत्ययः भवति चोरभयम् इति रूपं भवति तत्र पश्यतु, ततः समस्तात् पदात् विभक्तिः योजनीया इति भवति। समासे किं करणीयं? समासे समस्तात् पदात् विभक्तिः योजनीया। यथा तत्र पश्यतु, शास्त्रे निपुणः इति अस्ति। तर्हि शास्त्रे इत्यस्य किं तत्र शास्त्रशब्दः नी प्रत्ययः, सप्तमी एकवचनं। निपुणशब्दस्य निपुण अनन्तरं सुप्रत्ययः। एवं तत्समासः भवति चेत् शास्त्रनिपुण इति भवति। तत्र नी प्रत्ययः अपि लुप्यते, सुप्रत्ययः अपि लुप्यते। तद्वयं मिलित्वा शास्त्रनिपुण इति प्रातिपदिकं भवति। तस्मात् प्रातिपदिकात् सुप्रत्ययः भवति। सुप्रत्ययः भवति चेत् तत्र शास्त्रनिपुण इति तत्र रूपं भवति। शास्त्रनिपुणः इति तत्र रूपं भवति इति तस्य एवं तस्य प्रक्रिया भवति इत्यर्थः। तत्र पश्यतु, पुनः अग्रे गच्छामः वयम्। एतदेव तत्र उक्तमस्ति। तदेव तत्र यदा अस्माकं एतस्मिन् सुबन्तपदानि इति वयं दृष्टवन्तः। तदनन्तरं पुनः अग्रे समर्थानि पदानि इति तत्र तदेव उक्तं। समर्थानां पदानां मध्ये एव समासः भवति। पदानां परस्परान्वयः यदि भवति तर्हि पदानि समर्थानि इति उच्यन्ते। सीतायाः पतिः इति विवरणं तत्र दत्तमस्ति। यदा समर्थानि द्वयोः पदयोः मध्ये सामर्थ्यमस्ति वा न वा इति प्रश्नद्वारा तत् कर्तुं शक्यते। कथं? सीतायाः पतिः इत्यत्र द्वौ प्रश्नौ करणीयौ। सीतायाः कः इति, कस्याः पतिः इति च। तर्हि यदा सीतायाः कः इति प्रश्नस्य पतिः इति उत्तरं लभ्यते, कस्याः पतिः इति प्रश्नस्य सीतायाः इति उत्तरं लभ्यते, तर्हि तयोः मध्ये सामर्थ्यमस्ति इति ज्ञायते। तत्र एवं सामर्थ्यस्य अवगमनं करणीयम्। एतदेव किञ्चित् एनिमेशन् द्वारा पश्यामः। द्वयोः पदयोः परस्परेण अन्वयः एव सामर्थ्यम् इति वयं जानीमः। तत्र द्वयोः पदयोः मध्ये सामर्थ्यम् अस्ति वा न वा इति परीक्षा कथं करणीया? अत्र एकः उपायः अनुसरणीयः। ययोः द्वयोः पदयोः मध्ये समासः भवति तत्र द्वयोः पदार्थयोः अपि प्रश्नः करणीयः। यथा सीतायाः पतिः इति द्वयोः पदयोः मध्ये समासे करणीये सीतायाः कः इति प्रश्नः, तथैव कस्याः पतिः इत्यपि प्रश्नः करणीयः। तत्र यदि सीतायाः कः इति प्रश्ने सीतायाः पतिः इत्युत्तरं लभ्यते, तथैव कस्याः पतिः इति प्रश्ने सीतायाः पतिः इति उत्तरं लभ्यते, तर्हि सीतायाः पतिः इति द्वयोः पदयोः मध्ये सामर्थ्यम् अस्ति इति निर्णयः कर्तुं शक्यते। यत्र तु प्रश्ने कृते अन्यदेव उत्तरं लभ्यते तत्र तयोः सामर्थ्यं नास्ति इति निर्णयः। यथा पुत्रः सीतायाः, पतिः राधायाः। अत्र सीतायाः पतिः इति उभयत्र प्रश्नं कुर्मः। कस्याः? एवमेव कः इति तत्र प्रश्नं कुर्मः। सीतायाः कः
पतिः कस्याः इति। अत्र सीतायाः कः इति प्रश्ने सीतायाः पुत्रः इति उत्तरं लभ्यते। एवमेव पतिः कस्याः इति प्रश्ने पतिः राधायाः इति उत्तरं लभ्यते। अतः अत्र सीतायाः पतिः इति एतयोः पदयोः मध्ये सामर्थ्यं नास्ति। विषयः इदानीं सम्यक् अवगतः स्यात्। अर्थात् कथं द्वयोः सामर्थ्यम् असामर्थ्यम् इति अस्माभिः द्रष्टव्यम् इति। तर्हि किञ्चित् वयं पश्यतु, इति एतद् अस्माभिः चर्चितः विषयः, तत्र इदानीं तद् दर्शितः विषयः। एवं समासकरणस्य कश्चन अपरः विषयः अस्ति। समासः तदा एव भवति यदा समासकरणे इच्छा भवति। तदेव अहम् उक्तवान्। समासकरणं कम्पल्सरी नास्ति, समासेनैव वक्तव्यम् इति नियमः नास्ति सर्वत्र। केषुचित् पदेषु समासः अवश्यं करणीयः इत्यपि अस्ति, सर्वत्र नास्ति। यत्र यदा इच्छा नास्ति तदा विग्रहवाक्यस्य प्रयोगः क्रियते। यदा उदाहरणाय सीतापतिं प्रणमामि इत्यपि प्रयोगं कर्तुं शक्नुमः, सीतायाः पतिं प्रणमामि इत्यपि प्रयोगं कर्तुं शक्नुमः। तत्र द्वयोरपि तत्र एतदस्ति, अर्थात् तत्र समस्या नास्ति वक्तुं। केषुचित् पदेषु समासः अवश्यं करणीयः इत्यपि अस्ति। तत्र समासस्य अभावे समासगत पदेभ्यः अन्यैः पदैः विग्रहवाक्यं प्रयुज्यते। अर्थात् केषाञ्चन पदानां समासस्य अभावे समासगत पदेभ्यः अन्यैः पदैः विग्रहवाक्यं प्रयुज्यते इति अस्ति। तद् अव्ययीभावसमासे एतस्य विवरणम् अधिकं भवति। अर्थात् कुत्रचित् एवं कारणं समासेनैव शब्दस्य प्रयोगः करणीयः इति तत्र नियमः अस्ति। पश्यतु, इदानीं किञ्चित् उदाहरणं तत्र अस्ति। द्वयोः पदयोः मध्ये सामर्थ्ये सत्यपि यदि तयोः द्वयोः पदयोः मध्ये समासविधायकं सूत्रमस्ति तदा एव समासः भवति। अर्थात् तदर्थं नियमाः सन्ति, सूत्राणि सन्ति। सूत्राणाम् आधारेणैव समासः भवति। तस्मादेव समासविधायकानि सूत्राणि भवन्ति। यदि समासविधायकं सूत्रं नास्ति तर्हि समासः न भवति। यदा तत्र उदाहरणाय पश्यतु, गुरवे दक्षिणा, समासः न भवति। तत्र गुरोः दक्षिणा इति भवति चेत् गुरुदक्षिणा इति समासः भवति। भवन्तः वक्तुं शक्नुवन्ति गुरवे दक्षिणा इति, गुरवे दक्षिणा इति वक्तुं शक्नुवन्ति, परन्तु गुरवे दक्षिणा इति तत्र चतुर्थी अनन्तरं तत्र दक्षिणा इति शब्दः, एतयोर्मध्ये समासविधायकं सूत्रं नास्ति। तेन कारणेन तत्र गुरुदक्षिणा इति भवन्तः वक्तुं न शक्नुवन्ति। गुरवे दक्षिणा, गुरुदक्षिणा प्रयोगः शुद्धः, गुरवे दक्षिणा इति भवन्तः वक्तुं शक्नुवन्ति, तत्र दोषः नास्ति। परन्तु भवन्तः गुरुदक्षिणा इति वक्तुं न शक्नुवन्ति। ज्ञातं खलु? गुरोः दक्षिणा गुरुदक्षिणा इति भवति, तत्र समासः भवति, तत्र सूत्रमस्ति। तेन कारणेन समासः भवति, अन्यत्र न भवति। इति पदानां द्वयोः पदयोः मध्ये सामर्थ्यमस्ति चेत् समासः भवति इति दार्ष्ट्यं न करणीयं। महोदय एवमस्ति, गुरवे दक्षिणा इत्यत्र अन्वयः अस्ति खलु, तर्हि अहं समासं करोमि इति वदति चेत् न कर्तव्यम् इति उत्तरं। कारणं सूत्रमपि आवश्यकं, तत्र नियमः अपि आवश्यकः। तर्हि तत्र एवमस्ति। इदानीं पश्यतु, एतत् पूर्वम् अस्माभिः दृष्टं, द्वयोः पदयोः मेलनेन यत् नूतनपदं सञ्जातं तद् समस्तपदम् इत्युच्यते। अनन्तरं समस्तपदे यत् प्रथमं पदं तत् पूर्वपदम् इत्युच्यते। समस्तपदे यत् अन्त्यं पदं तद् उत्तरपदम् इत्युच्यते। अनन्तरं विग्रहवाक्यम् इति अस्ति। यद् वाक्यं समासस्य अर्थं बोधयति तत् विग्रहवाक्यम् इत्युच्यते। एतत् विग्रहः इति नाम्ना अपि व्यवह्रियते। यथा सीतापतिः इति समस्तपदस्य अर्थं सीतायाः पतिः इति वाक्यं बोधयति। अतः सीतायाः पतिः इत्येतत् विग्रहवाक्यम् इत्युच्यते। एतदेव
भवताम् अत्रापि एतत् दत्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। एतत् भवतां पुस्तके एवं दत्तमस्ति। विग्रहः इति अस्ति। पश्यतु, वृत्त्यर्थावबोधकं वाक्यं विग्रहः। वृत्तिः समासादि। वयं जानीमः वृत्त्यर्थावबोधकं, वृत्तौ यः अर्थः भवति, वृत्ति इति पञ्चवृत्तयः, तद् वयम् आरम्भे दृष्टवन्तः। वृत्त्यर्थावबोधकं वाक्यं विग्रहः। वृत्तिः समासादि। समासादेः अर्थं बोधयितुं यद् वाक्यम् उच्यते तद् वाक्यं विग्रहः इति व्यवह्रियते। यथा वृक्षमूलम् इति समासः। वृक्षस्य मूलम् इति विग्रहः। पश्यतु, वृक्षमूलम् इति समासः, वृक्षस्य मूलम् इति विग्रहः। इति विग्रहः इति भवति। विग्रहः द्विधा भवति। तस्मिन् विषये वयम् अग्रिमे वर्गे चर्चां कुर्मः। इदानीं वयम् अत्र तिष्ठामः। सर, अद्य कक्षायाः कृपया PDF प्रेषयन्ति चेत् सम्यक् भवेत्। धन्यवादः। श्रीराम, भवान् शान्तिमन्त्रं वदतु, तदनन्तरं वयं चर्चामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।